अथ षोडशोऽध्यायः श्रीभगवानुवाच अभयं सत्त्वसंशुद्धि ज्ञानयोगव्यवस्थितिः दानं दमश्च यज्ञश्च स्वाध्यायस्तपार्जवम् अहिंसा सत्यमक्रोधस्त्यागः शान्तिरपैशुनं दया भूतेष्वलोलुप्त्वं माधवं हीरचापलं तेजः क्षमा धृतिः शौचं मद्रोहो नातिमानिता भवन्ति सम्पदं देवी मभिजातस्य भारत दम्भो दर्पोऽभिमानश्च क्रोधः पारुष्यमेव च अज्ञानं चाभिजातं पार्थ सम्पदमासुरीं दैवी सम्पदविमोक्षाय निबन्धयासुरीमतामाशु च सम्पदं देवी मभिजातस्य पाण्डव द्वौ स्वर्गौ लोकेस्मिन् दैवासुर एव च दैवो विस्तरशः प्रोक्ता आसुरं पार्थमे शृणु प्रवृत्तिं च निवृत्तिं च जना न विदुरासुराः न शौचं नापि च चारु न सत्यं तेषु विद्यते असत्यमप्रतिष्ठन्ते जगदाहुरनीश्वरम् अपरस्परसम्भूतं किमन्यत् कामहैतुकम् एतां दृष्टिमवस्तभ्य नष्टात्मानोर्बहुल्य प्रपञ्चोग्रकर्माण छायाय जगतो हिताः काममाश्रित्य दुष्पूरं दम्भमानमदान् महादगृत्वसद्ग्रान् प्रवर्तन्ते शुचिव्रताः चिन्तामपरिमेयं च प्रलयान्ताः शुचिव्रताः कामपरमाः एतावदिति निश्चिताः आशापाशसदैर्बद्धाः कामक्रोधपरायणाः यन्त्रे कामभोगार्थं मन्नायेनार्थसंशया इदमद्य मया लब्धमिमं प्राप्स्ये मनोरथम् इदमस्तीदमपि मे भविष्यति पुनर्धरम् असौ मया हतः शत्रुः हनिष्ये च परानपि ईश्वरोऽहमहं भोगे सिद्धोढबलवान् सुखी आर्दोऽभिजनवानस्मि कोऽन्यस्ति सदृशो मया यक्षेदास्मि मोदिष्य इतज्ञानविमोहिता आत्मसम्भविता शब्दाधनम् अनेकचित्रविभ्रान्ता महाजालसमपिता प्रसक्ता कामभोगेषु प्रदन्ते नरकेषु च आत्मसम्भविता शब्दाधनमानमदान् महादगृत्वसद्ग्रान् प्रवर्तन्ते शुचिव्रताः अहंकार बलं दर्पं कामक्रोध च संश्रिता मामात्मप्रदेह